ಎಲ್ರಿಗೂ ನಮಸ್ಕಾರ. ಇವತ್ತು ಶ್ರೀ ಮಹಾವಿಷ್ಣು ದೇವರು ಇಡೀ ಜಗತ್ತನ್ನು ಉಳಿಸಿದ ದಿನ. ಯಾಕಂದ್ರೆ ಈ ದಿನವೇ ಶ್ರೀ ಮಹಾವಿಷ್ಣು ದೇವರು ಕೂರ್ಮಾವತಾರ ತಗೊಂಡು ದಟ್ಟ ದರಿದ್ರತೆಯಿಂದ ಬಳಲುತ್ತಿದ್ದ ಜಗತ್ತನ್ನು ಉಳಿಸಿದ್ರು. ಇವತ್ತು ಕೂರ್ಮ ಜಯಂತಿ. ಎಷ್ಟೇ ವರ್ಷ ಕಳೆದ್ರೂ ಇಂತಹ ಕೂರ್ಮ ಜಯಂತಿ ಮರಳಿ ಬರುವುದಿಲ್ಲ. ಯಾಕಂದ್ರೆ ಈ ಬಾರಿ ಕೂರ್ಮ ಜಯಂತಿ ಅನುರಾಧ ನಕ್ಷತ್ರ ಮತ್ತು ಅಪರೂಪಕ್ಕೆ ಬರುವ ಶಿವಯೋಗದಲ್ಲಿ ಬಂದಿದೆ. ಮಂತ್ರ ಕೇಳುವ ಮೊದಲು ಕೂರ್ಮಾವತಾರದಿಂದ ನಾವು ಏನು ಕಲಿಯಬೇಕು ಅಂತ ಹೇಳ್ತೇನೆ. ಸಮುದ್ರದಲ್ಲಿದ್ದ ಲಕ್ಷ್ಮೀದೇವಿಯನ್ನು ಹೊರಗಡೆ ತರುವುದಕ್ಕೋಸ್ಕರ ಸಮುದ್ರ ಮಂಥನವನ್ನು ಮಾಡಲಾಯಿತು. ಸಮುದ್ರ ಮಂಥನದ ಸಮಯದಲ್ಲಿ ಮಂದಾರ ಪರ್ವತ ಮುಳುಗ್ಲಿಕ್ಕೆ ಶುರುವಾಯಿತು. ಆಗ ಶ್ರೀ ಮಹಾವಿಷ್ಣು ದೇವರು ಕೂರ್ಮಾವತಾರ ತಗೊಂಡು ಮಂದಾರ ಪರ್ವತಕ್ಕೆ ಕೆಳಗಿನಿಂದ ಆಧಾರ ಕೊಟ್ಟರು. ಇದರಿಂದ ಸಮುದ್ರ ಮಂಥನ ಸುಸೂತ್ರವಾಗಿ ನಡೆಯಿತು ಮತ್ತು ಸಮುದ್ರದಿಂದ ಅಮೃತ ಹಾಗೂ ಲಕ್ಷ್ಮೀದೇವಿ ಕೂಡ ಹೊರಗಡೆ ಬಂದ್ರು. ಕೂರ್ಮಾವತಾರದಿಂದ ನಾವು ಕಷ್ಟದ ಪರಿಸ್ಥಿತಿಯ ವಿರುದ್ಧ ಹೋರಾಡುವ ಛಲ, ನಿಸ್ವಾರ್ಥ ಸೇವೆ ಮತ್ತು ಐಕ್ಯತೆಯನ್ನು ಕಲಿಬೇಕು. ನೋಡಿ, ಕೂರ್ಮದೇವರು ಇದ್ದದ್ರಿಂದ ಮಂದಾರ ಪರ್ವತ ಕ್ಷೀರಸಾಗರದಲ್ಲಿ ಮುಳುಗ್ಲಿಲ್ಲ. ಅದೇ ರೀತಿ ಕಷ್ಟದ ಪರಿಸ್ಥಿತಿಯಲ್ಲಿ ಇದ್ದಾಗ ನಾವು ನಮ್ಮ ಒಳಗಿನ ಶಕ್ತಿಯನ್ನು ಎಚ್ಚರಿಸಬೇಕು ಮತ್ತು ನಮ್ಮ ಜೀವನವನ್ನು ಮುಳುಗುವುದರಿಂದ ಕಾಪಾಡಿಕೊಳ್ಬೇಕು. ಇವತ್ತು ನಾವು ಕೇಳ್ತಿರುವ ಶಕ್ತಿಶಾಲಿ ಕೂರ್ಮದೇವರ ಮಂತ್ರ ಶ್ರೀಮದ್ ಭಾಗವತದಿಂದ ತೆಗೆದುಕೊಂಡಿರುವುದು. ಈ ಮಂತ್ರವನ್ನು ಇವತ್ತು ಭಕ್ತಿಯಿಂದ ಕೇಳಿದ್ರೆ ಮುಂದಿನ 500 ಜನ್ಮಗಳವರೆಗೆ ಶ್ರೀ ಮಹಾವಿಷ್ಣು ದೇವರ ಕೃಪಾಕಟಾಕ್ಷ ನಮ್ಮ ಮೇಲೆ ಸದಾ ಇರ್ತದೆ ಮತ್ತು ಬಹುಕಾಲದಿಂದ ಇದ್ದ ದಟ್ಟ ದರಿದ್ರತೆ ದೂರವಾಗ್ತದೆ. ಈಗ ಇವತ್ತಿನ ಪ್ರಶ್ನೆಯನ್ನು ನೋಡುವ. ಕೂರ್ಮ ಅಂದರೆ ಆಮೆ ಹೇಗೆ ಸದ್ದು ಮಾಡುತ್ತದೆ? ಎ ನಾಯಿಯ ರೀತಿ, ಬಿ ಬೆಕ್ಕಿನ ರೀತಿ, ಸಿ ಕಾಗೆಯ ರೀತಿ, ಡಿ ಹಾವಿನ ರೀತಿ. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರನ್ನು ನಾಳಿನ ವಿಡಿಯೋದಲ್ಲಿ ಹೇಳ್ತೇನೆ. ಬನ್ನಿ, ಈಗ ಈ ಶಕ್ತಿಶಾಲಿ ಕೂರ್ಮ ಜಯಂತಿ ಮಂತ್ರವನ್ನು 108 ಬಾರಿ ಭಕ್ತಿಯಿಂದ ಕೇಳುವ. ಅದಕ್ಕಿಂತ ಮುಂಚೆ ಓಂ ಕೂರ್ಮದೇವಾಯ ನಮಃ ಅಂತ ಕಮೆಂಟ್ ಮಾಡಿ. ಚಾನಲಿಗೆ ಹೊಸಬ್ರಾಗಿದ್ರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ, ಹತ್ರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ, ಆಲ್ ಅನ್ನೋ ಆಪ್ಷನ್ ಅನ್ನ ಸೆಲೆಕ್ಟ್ ಮಾಡಿ. त्वं देव शक्त्यां गुणकर्मयोनौ रेतस्त्वजायां कविमादधे अजः ततो वयं सत्प्रमुखा यदर्थे बभूविमात्मन् करवाम किं ते। त्वं देव शक्त्यां गुणकर्मयोनौ रेतस्त्वजायां कविमादधे अजः ततो वयं सत्प्रमुखा यदर्थे बभूविमात्मन् करवाम किं ते। त्वं देव शक्त्यां गुणकर्मयोनौ रेतस्त्वजायां कविमादधे अजः ततो वयं सत्प्रमुखा यदर्थे बभूविमात्मन् करवाम किं ते। त्वं देव शक्त्यां गुणकर्मयोनौ रेतस्त्वजायां कविमादधे अजः ततो वयं सत्प्रमुखा यदर्थे बभूविमात्मन् करवाम किं ते। त्वं देव शक्त्यां गुणकर्मयोनौ रेतस्त्वजायां कविमादधे अजः ततो वयं सत्प्रमुखा यदर्थे बभूविमात्मन् करवाम किं ते। त्वं देव शक्त्यां गुणकर्मयोनौ रेतस्त्वजायां कविमादधे अजः ततो वयं सत्प्रमुखा यदर्थे बभूविमात्मन् करवाम किं ते। त्वं देव शक्त्यां गुणकर्मयोनौ रेतस्त्वजायां कविमादधे अजः ततो वयं सत्प्रमुखा यदर्थे बभूविमात्मन् करवाम किं ते। त्वं देव शक्त्यां गुणकर्मयोनौ रेतस्त्वजायां कविमादधे अजः ततो वयं सत्प्रमुखा यदर्थे बभूविमात्मन् करवाम किं ते। त्वं देव शक्त्यां गुणकर्मयोनौ रेतस्त्वजायां कविमादधे अजः ततो वयं सत्प्रमुखा यदर्थे बभूविमात्मन् करवाम किं ते। त्वं देव शक्त्यां गुणकर्मयोनौ रेतस्त्वजायां कविमादधे अजः। ततो वयं सत्प्रमुखा यदर्थे बभूविमात्मन् करवाम किं ते। त्वं देवशक्त्यां गुणकर्मयोनौ रेतस्त्वजायां कविमादधे अजः। ततो वयं सत्प्रमुखा यदर्थे बभूविमात्मन् करवाम किं ते। त्वं देवशक्त्यां गुणकर्मयोनौ रेतस्त्वजायां कविमादधे अजः। ततो वयं सत्प्रमुखा यदर्थे बभूविमात्मन् करवाम किं ते। त्वं देवशक्त्यां गुणकर्मयोनौ रेतस्त्वजायां कविमादधे अजः। ततो वयं सत्प्रमुखा यदर्थे बभूविमात्मन् करवाम किं ते। त्वं देवशक्त्यां गुणकर्मयोनौ रेतस्त्वजायां कविमादधे अजः। ततो वयं सत्प्रमुखा यदर्थे बभूविमात्मन् करवाम किं ते। त्वं देवशक्त्यां गुणकर्मयोनौ रेतस्त्वजायां कविमादधे अजः। ततो वयं सत्प्रमुखा यदर्थे बभूविमात्मन् करवाम किं ते। त्वं देवशक्त्यां गुणकर्मयोनौ रेतस्त्वजायां कविमादधे अजः। ततो वयं सत्प्रमुखा यदर्थे बभूविमात्मन् करवाम किं ते। त्वं देवशक्त्यां गुणकर्मयोनौ रेतस्त्वजायां कविमादधे अजः। ततो वयं सत्प्रमुखा यदर्थे बभूविमात्मन् करवाम किं ते। त्वं देवशक्त्यां गुणकर्मयोनौ रेतस्त्वजायां कविमादधे अजः। ततो वयं सत्प्रमुखा यदर्थे बभूविमात्मन् करवाम किं ते। त्वं देवशक्त्यां गुणकर्मयोनौ रेतस्त्वजायां कविमादधे अजः। ततो वयं सत्प्रमुखा यदर्थे बभूविमात्मन् करवाम किं ते। त्वं देवशक्त्यां गुणकर्मयोनौ रेतस्त्वजायां कविमादधे अजः। ततो वयं सत्प्रमुखा यदर्थे बभूविमात्मन् करवाम किं ते। त्वं देवशक्त्यां गुणकर्मयोनौ रेतस्त्वजायां कविमादधे अजः। ततो वयं सत्प्रमुखा यदर्थे बभूविमात्मन् करवाम किं ते। त्वं देवशक्त्यां गुणकर्मयोनौ रेतस्त्वजायां कविमादधे अजः। ततो वयं सत्प्रमुखा यदर्थे बभूविमात्मन् करवाम किं ते। त्वं देवशक्त्यां गुणकर्मयोनौ रेतस्त्वजायां कविमादधे अजः। ततो वयं सत्प्रमुखा यदर्थे बभूविमात्मन् करवाम किं ते। त्वं देवशक्त्यां गुणकर्मयोनौ रेतस्त्वजायां कविमादधे अजः। ततो वयं सत्प्रमुखा यदर्थे बभूविमात्मन् करवाम किं ते। त्वं देवशक्त्यां गुणकर्मयोनौ रेतस्त्वजायां कविमादधे अजः। ततो वयं सत्प्रमुखा यदर्थे बभूविमात्मन् करवाम किं ते। त्वं देवशक्त्यां गुणकर्मयोनौ रेतस्त्वजायां कविमादधे अजः। ततो वयं सत्प्रमुखा यदर्थे बभूविमात्मन् करवाम किं ते। त्वं देवशक्त्यां गुणकर्मयोनौ रेतस्त्वजायां कविमादधे अजः। ततो वयं सत्प्रमुखा यदर्थे बभूविमात्मन् करवाम किं ते। त्वं देवशक्त्यां गुणकर्मयोनौ रेतस्त्वजायां कविमादधे अजः। ततो वयं सत्प्रमुखा यदर्थे बभूविमात्मन् करवाम किं ते। त्वं देव शक्त्यां गुणकर्मयोनौ रेतस्त्वजायां कविमादधेयजः। ततो वयं सत्प्रमुखा यदर्थे बभूविमात्मन् करवाम किं ते। त्वं देव शक्त्यां गुणकर्मयोनौ रेतस्त्वजायां कविमादधेयजः। ततो वयं सत्प्रमुखा यदर्थे बभूविमात्मन् करवाम किं ते। त्वं देव शक्त्यां गुणकर्मयोनौ रेतस्त्वजायां कविमादधेयजः। ततो वयं सत्प्रमुखा यदर्थे बभूविमात्मन् करवाम किं ते। त्वं देव शक्त्यां गुणकर्मयोनौ रेतस्त्वजायां कविमादधेयजः। ततो वयं सत्प्रमुखा यदर्थे बभूविमात्मन् करवाम किं ते। त्वं देव शक्त्यां गुणकर्मयोनौ रेतस्त्वजायां कविमादधेयजः। ततो वयं सत्प्रमुखा यदर्थे बभूविमात्मन् करवाम किं ते। त्वं देव शक्त्यां गुणकर्मयोनौ रेतस्त्वजायां कविमादधेयजः। ततो वयं सत्प्रमुखा यदर्थे बभूविमात्मन् करवाम किं ते। त्वं देव शक्त्यां गुणकर्मयोनौ रेतस्त्वजायां कविमादधेयजः। ततो वयं सत्प्रमुखा यदर्थे बभूविमात्मन् करवाम किं ते। त्वं देव शक्त्यां गुणकर्मयोनौ रेतस्त्वजायां कविमादधेयजः। ततो वयं सत्प्रमुखा यदर्थे बभूविमात्मन् करवाम किं ते। त्वं देव शक्त्यां गुणकर्मयोनौ रेतस्त्वजायां कविमादधेयजः। ततो वयं सत्प्रमुखा यदर्थे बभूविमात्मन् करवाम किं ते। त्वं देव शक्त्यां गुणकर्मयोनौ रेतस्त्वजायां कविमादधेयजः। ततो वयं सत्प्रमुखा यदर्थे बभूविमात्मन् करवाम किं ते। त्वं देव शक्त्यां गुणकर्मयोनौ रेतस्त्वजायां कविमादधेयजः। ततो वयं सत्प्रमुखा यदर्थे बभूविमात्मन् करवाम किं ते। त्वं देव शक्त्यां गुणकर्मयोनौ रेतस्त्वजायां कविमादधेयजः। ततो वयं सत्प्रमुखा यदर्थे बभूविमात्मन् करवाम किं ते। त्वं देव शक्त्यां गुणकर्मयोनौ रेतस्त्वजायां कविमादधेयजः। ततो वयं सत्प्रमुखा यदर्थे बभूविमात्मन् करवाम किं ते। त्वं देव शक्त्यां गुणकर्मयोनौ रेतस्त्वजायां कविमादधेयजः। ततो वयं सत्प्रमुखा यदर्थे बभूविमात्मन् करवाम किं ते। त्वं देव शक्त्यां गुणकर्मयोनौ रेतस्त्वजायां कविमादधेयजः। ततो वयं सत्प्रमुखा यदर्थे बभूविमात्मन् करवाम किं ते। त्वं देव शक्त्यां गुणकर्मयोनौ रेतस्त्वजायां कविमादधेयजः। ततो वयं सत्प्रमुखा यदर्थे बभूविमात्मन् करवाम किं ते। त्वं देव शक्त्यां गुणकर्मयोनौ रेतस्त्वजायां कविमादधेयजः। ततो वयं सत्प्रमुखा यदर्थे बभूविमात्मन् करवाम किं ते। त्वं देव शक्त्यां गुणकर्मयोनौ रेतस्त्वजायां कविमादधेयजः। ततो वयं सत्प्रमुखा यदर्थे बभूविमात्मन् करवाम किं ते। त्वं देव शक्त्यां गुणकर्मयोनौ रेतस्त्वजायां कविमादधेयजः। ततो वयं सत्प्रमुखायदर्थे बभूविमात्मन् करवाम किं ते। त्वं देवशक्त्यां गुणकर्मयोनौ रेतस्त्वजायां कविमादधेयजः। ततो वयं सत्प्रमुखायदर्थे बभूविमात्मन् करवाम किं ते। त्वं देवशक्त्यां गुणकर्मयोनौ रेतस्त्वजायां कविमादधेयजः। ततो वयं सत्प्रमुखायदर्थे बभूविमात्मन् करवाम किं ते। त्वं देवशक्त्यां गुणकर्मयोनौ रेतस्त्वजायां कविमादधेयजः। ततो वयं सत्प्रमुखायदर्थे बभूविमात्मन् करवाम किं ते। त्वं देवशक्त्यां गुणकर्मयोनौ रेतस्त्वजायां कविमादधेयजः। ततो वयं सत्प्रमुखायदर्थे बभूविमात्मन् करवाम किं ते। त्वं देवशक्त्यां गुणकर्मयोनौ रेतस्त्वजायां कविमादधेयजः। ततो वयं सत्प्रमुखायदर्थे बभूविमात्मन् करवाम किं ते। त्वं देवशक्त्यां गुणकर्मयोनौ रेतस्त्वजायां कविमादधेयजः। ततो वयं सत्प्रमुखायदर्थे बभूविमात्मन् करवाम किं ते। त्वं देवशक्त्यां गुणकर्मयोनौ रेतस्त्वजायां कविमादधेयजः। ततो वयं सत्प्रमुखायदर्थे बभूविमात्मन् करवाम किं ते। त्वं देवशक्त्यां गुणकर्मयोनौ रेतस्त्वजायां कविमादधेयजः। ततो वयं सत्प्रमुखायदर्थे बभूविमात्मन् करवाम किं ते। त्वं देवशक्त्यां गुणकर्मयोनौ रेतस्त्वजायां कविमादधेयजः। ततो वयं सत्प्रमुखायदर्थे बभूविमात्मन् करवाम किं ते। त्वं देवशक्त्यां गुणकर्मयोनौ रेतस्त्वजायां कविमादधेयजः। ततो वयं सत्प्रमुखायदर्थे बभूविमात्मन् करवाम किं ते। त्वं देवशक्त्यां गुणकर्मयोनौ रेतस्त्वजायां कविमादधेयजः। ततो वयं सत्प्रमुखायदर्थे बभूविमात्मन् करवाम किं ते। त्वं देवशक्त्यां गुणकर्मयोनौ रेतस्त्वजायां कविमादधेयजः। ततो वयं सत्प्रमुखायदर्थे बभूविमात्मन् करवाम किं ते। त्वं देवशक्त्यां गुणकर्मयोनौ रेतस्त्वजायां कविमादधेयजः। ततो वयं सत्प्रमुखायदर्थे बभूविमात्मन् करवाम किं ते। त्वं देवशक्त्यां गुणकर्मयोनौ रेतस्त्वजायां कविमादधेयजः। ततो वयं सत्प्रमुखायदर्थे बभूविमात्मन् करवाम किं ते। त्वं देवशक्त्यां गुणकर्मयोनौ रेतस्त्वजायां कविमादधेयजः। ततो वयं सत्प्रमुखायदर्थे बभूविमात्मन् करवाम किं ते। त्वं देवशक्त्यां गुणकर्मयोनौ रेतस्त्वजायां कविमादधेयजः। ततो वयं सत्प्रमुखायदर्थे बभूविमात्मन् करवाम किं ते। त्वं देवशक्त्यां गुणकर्मयोनौ रेतस्त्वजायां कविमादधेयजः। ततो वयं सत्प्रमुखायदर्थे बभूविमात्मन् करवाम किं ते। त्वं देवशक्त्यां गुणकर्मयोनौ रेतस्त्वजायां कविमादधेयजः। ततो वयं सत्प्रमुखायदर्थे बभूविमात्मन् करवाम किं ते। त्वं देव शक्त्यां गुणकर्मयोनौ रेतस्त्वजायां कविमादधे अजः। ततो वयं सत्प्रमुखा यदर्थे बभूविमात्मन् करवाम किं ते। त्वं देव शक्त्यां गुणकर्मयोनौ रेतस्त्वजायां कविमादधे अजः। ततो वयं सत्प्रमुखा यदर्थे बभूविमात्मन् करवाम किं ते। त्वं देव शक्त्यां गुणकर्मयोनौ रेतस्त्वजायां कविमादधे अजः। ततो वयं सत्प्रमुखा यदर्थे बभूविमात्मन् करवाम किं ते। त्वं देव शक्त्यां गुणकर्मयोनौ रेतस्त्वजायां कविमादधे अजः। ततो वयं सत्प्रमुखा यदर्थे बभूविमात्मन् करवाम किं ते। त्वं देव शक्त्यां गुणकर्मयोनौ रेतस्त्वजायां कविमादधे अजः। ततो वयं सत्प्रमुखा यदर्थे बभूविमात्मन् करवाम किं ते। त्वं देव शक्त्यां गुणकर्मयोनौ रेतस्त्वजायां कविमादधे अजः। ततो वयं सत्प्रमुखा यदर्थे बभूविमात्मन् करवाम किं ते। त्वं देव शक्त्यां गुणकर्मयोनौ रेतस्त्वजायां कविमादधे अजः। ततो वयं सत्प्रमुखा यदर्थे बभूविमात्मन् करवाम किं ते। त्वं देव शक्त्यां गुणकर्मयोनौ रेतस्त्वजायां कविमादधे अजः। ततो वयं सत्प्रमुखा यदर्थे बभूविमात्मन् करवाम किं ते। त्वं देव शक्त्यां गुणकर्मयोनौ रेतस्त्वजायां कविमादधे अजः। ततो वयं सत्प्रमुखा यदर्थे बभूविमात्मन् करवाम किं ते। त्वं देव शक्त्यां गुणकर्मयोनौ रेतस्त्वजायां कविमादधे अजः। ततो वयं सत्प्रमुखा यदर्थे बभूविमात्मन् करवाम किं ते। त्वं देव शक्त्यां गुणकर्मयोनौ रेतस्त्वजायां कविमादधे अजः। ततो वयं सत्प्रमुखा यदर्थे बभूविमात्मन् करवाम किं ते। त्वं देव शक्त्यां गुणकर्मयोनौ रेतस्त्वजायां कविमादधे अजः। ततो वयं सत्प्रमुखा यदर्थे बभूविमात्मन् करवाम किं ते। त्वं देव शक्त्यां गुणकर्मयोनौ रेतस्त्वजायां कविमादधे अजः। ततो वयं सत्प्रमुखा यदर्थे बभूविमात्मन् करवाम किं ते। त्वं देव शक्त्यां गुणकर्मयोनौ रेतस्त्वजायां कविमादधे अजः। ततो वयं सत्प्रमुखा यदर्थे बभूविमात्मन् करवाम किं ते। त्वं देव शक्त्यां गुणकर्मयोनौ रेतस्त्वजायां कविमादधे अजः। ततो वयं सत्प्रमुखा यदर्थे बभूविमात्मन् करवाम किं ते। त्वं देव शक्त्यां गुणकर्मयोनौ रेतस्त्वजायां कविमादधे अजः। ततो वयं सत्प्रमुखा यदर्थे बभूविमात्मन् करवाम किं ते। त्वं देव शक्त्यां गुणकर्मयोनौ रेतस्त्वजायां कविमादधे अजः। ततो वयं सत्प्रमुखा यदर्थे बभूविमात्मन् करवाम किं ते। त्वं देव शक्त्यां गुणकर्मयोनौ रेतस्त्वजायां कविमादधे अजः। ततो वयं सत्प्रमुखा यदर्थे बभूविमात्मन् करवाम किं ते। त्वं देव शक्त्यां गुणकर्मयोनौ रेतस्त्वजायां कविमादधे अजः। ततो वयं सत्प्रमुखा यदर्थे बभूविमात्मन् करवाम किं ते। त्वं देव शक्त्यां गुणकर्मयोनौ रेतस्त्वजायां कविमादधे अजः। ततो वयं सत्प्रमुखा यदर्थे बभूविमात्मन् करवाम किं ते। त्वं देव शक्त्यां गुणकर्मयोनौ रेतस्त्वजायां कविमादधे अजः। ततो वयं सत्प्रमुखा यदर्थे बभूविमात्मन् करवाम किं ते। त्वं देव शक्त्यां गुणकर्मयोनौ रेतस्त्वजायां कविमादधे अजः। ततो वयं सत्प्रमुखा यदर्थे बभूविमात्मन् करवाम किं ते। त्वं देव शक्त्यां गुणकर्मयोनौ रेतस्त्वजायां कविमादधे अजः। ततो वयं सत्प्रमुखा यदर्थे बभूविमात्मन् करवाम किं ते। त्वं देव शक्त्यां गुणकर्मयोनौ रेतस्त्वजायां कविमादधे अजः। ततो वयं सत्प्रमुखा यदर्थे बभूविमात्मन् करवाम किं ते। त्वं देव शक्त्यां गुणकर्मयोनौ रेतस्त्वजायां कविमादधे अजः। ततो वयं सत्प्रमुखा यदर्थे बभूविमात्मन् करवाम किं ते। त्वं देव शक्त्यां गुणकर्मयोनौ रेतस्त्वजायां कविमादधे अजः। ततो वयं सत्प्रमुखा यदर्थे बभूविमात्मन् करवाम किं ते। त्वं देव शक्त्यां गुणकर्मयोनौ रेतस्त्वजायां कविमादधे अजः। ततो वयं सत्प्रमुखा यदर्थे बभूविमात्मन् करवाम किं ते। त्वं देव शक्त्यां गुणकर्मयोनौ रेतस्त्वजायां कविमादधे अजः। ततो वयं सत्प्रमुखा यदर्थे बभूविमात्मन् करवाम किं ते। त्वं देव शक्त्यां गुणकर्मयोनौ रेतस्त्वजायां कविमादधे अजः। ततो वयं सत्प्रमुखा यदर्थे बभूविमात्मन् करवाम किं ते। त्वं देव शक्त्यां गुणकर्मयोनौ रेतस्त्वजायां कविमादधे अजः। ततो वयं सत्प्रमुखा यदर्थे बभूविमात्मन् करवाम किं ते। त्वं देव शक्त्यां गुणकर्मयोनौ रेतस्त्वजायां कविमादधे अजः। ततो वयं सत्प्रमुखा यदर्थे बभूविमात्मन् करवाम किं ते। त्वं देव शक्त्यां गुणकर्मयोनौ रेतस्त्वजायां कविमादधे अजः। ततो वयं सत्प्रमुखा यदर्थे बभूविमात्मन् करवाम किं ते। त्वं देव शक्त्यां गुणकर्मयोनौ रेतस्त्वजायां कविमादधे अजः। ततो वयं सत्प्रमुखा यदर्थे बभूविमात्मन् करवाम किं ते। त्वं देव शक्त्यां गुणकर्मयोनौ रेतस्त्वजायां कविमादधे अजः। ततो वयं सत्प्रमुखा यदर्थे बभूविमात्मन् करवाम किं ते। त्वं देव शक्त्यां गुणकर्मयोनौ रेतस्त्वजायां कविमादधे अजः। ततो वयं सत्प्रमुखा यदर्थे बभूविमात्मन् करवाम किं ते। त्वं देव शक्त्यां गुणकर्मयोनौ रेतस्त्वजायां कविमादधे अजः। ततो वयं सत्प्रमुखा यदर्थे बभूविमात्मन् करवाम किं ते। त्वं देव शक्त्यां गुणकर्मयोनौ रेतस्त्वजायां कविमादधे अजः। ततो वयं सत्प्रमुखा यदर्थे बभूविमात्मन् करवाम किं ते। त्वं देव शक्त्यां गुणकर्मयोनौ रेतस्त्वजायां कविमादधे अजः। ततो वयं सत्प्रमुखा यदर्थे बभूविमात्मन् करवाम किं ते। त्वं देव शक्त्यां गुणकर्मयोनौ रेतस्त्वजायां कविमादधे अजः। ततो वयं सत्प्रमुखा यदर्थे बभूविमात्मन् करवाम किं ते। त्वं देव शक्त्यां गुणकर्मयोनौ रेतस्त्वजायां कविमादधे अजः। ततो वयं सत्प्रमुखा यदर्थे बभूविमात्मन् करवाम किं ते। त्वं देव शक्त्यां गुणकर्मयोनौ रेतस्त्वजायां कविमादधे अजः। ततो वयं सत्प्रमुखा यदर्थे बभूविमात्मन् करवाम किं ते। त्वं देव शक्त्यां गुणकर्मयोनौ रेतस्त्वजायां कविमादधे अजः। ततो वयं सत्प्रमुखा यदर्थे बभूविमात्मन् करवाम किं ते। त्वं देव शक्त्यां गुणकर्मयोनौ रेतस्त्वजायां कविमादधे अजः। ततो वयं सत्प्रमुखा यदर्थे बभूविमात्मन् करवाम किं ते।